अथ विंशोऽध्यायः। श्रीशुक उवाच। अतः परं प्लक्षादीनां प्रमाणलक्षणसंस्थानतो वर्षविभाग उपवर्ण्यते। जम्बूद्वीपोऽयं यावत् प्रमाणविस्तारस्तावताक्षारोदधिना परिवेष्टितो यथा मेरुर्जम्बवाख्येन लवणोदधिरपि ततो द्विगुणविशालेन प्लक्षाख्येन परिक्षिप्तो यथा परिखा बाह्योपवनेन। प्लक्षो जम्बूप्रमाणो द्वीपाख्याकरो हिरण्मय उत्थितो यत्राग्निरुपास्ते सप्तजिह्वस्तस्याधिपतिः प्रियव्रतात्मज इद्मजिह्वः स्वं द्वीपं सप्तवर्षाणि विभज्य सप्तवर्षनामभ्य आत्मजेभ्य आकलय्य स्वयम् आत्मयोगेनोपरराम। शिवं यवसं सुभद्रं शान्तं क्षेमममृतमभयमिति वर्षाणि तेषु गिरयो नद्यश्च सप्तैवाभिज्ञाताः। मणिकूटो वज्रकूट इन्द्रसेनो ज्योतिष्मान् सुपर्णो हिरण्यष्ठिवो मेघमाल इति सेतुशैलाः। अरुणा नृम्णाङ्गिरसी सावित्री सुप्रभाता ऋतंभरा सत्यंभरा इति महानद्यः। यासां जलोपस्पर्शन विधूतरजस्तमसो हंसपतङ्गूर्ध्वायन सत्याङ्गसंज्ञाश्चत्वारो वर्णाः सहस्रायुषो विबुधोपमसन्दर्शन प्रजननाः स्वर्गद्वारं त्रय्या विद्यया भगवन्तं त्रयीमयं सूर्यम् आत्मानं यजन्ते। प्रत्नस्य विष्णोरूपं यत् सत्यस्यर्थस्य ब्रह्मणः अमृतस्य च मृत्योश्च सूर्यमात्मानमीमहीति। प्लक्षादिषु पंचसु पुरुषाणाम् आयुरिन्द्रियमोजस्सहो बलं बुद्धिर्विक्रम इति च सर्वेषाम् औत्पत्तिकी सिद्धिरविशेषेण वर्तते। प्लक्षः स्वसमानेनेक्षुरसोदेनावृतो यथा तथा द्वीपोऽपि शाल्मलो द्विगुणविशालः समानेन सुरोदेनावृतः परिवृङ्क्ते। यत्र ह वै शाल्मली प्लक्षायामा यस्यां वाव किल निलयमाहुर्भगवतश्छन्दस्तुतः पतत्रिराजस्य सा द्वीपहूतये उपलक्ष्यते। तद्वीपाधिपतिः प्रियव्रतात्मजो यज्ञबाहुः स्वसुतेभ्यः सप्तभ्यस्तन्नामानि सप्तवर्षाणि व्यभजत् सुरोचनं सौमनस्यं रमणकं देववर्षं पारिभद्रमाप्यायनमविज्ञातमिति। तेषु वर्षाद्रयो नद्यश्च सप्तैवाभिज्ञाताः। स्वरसः शतशृङ्गो वामदेवः कुन्दो मुकुन्दः पुष्पवर्षः सहस्रश्रुतिरिति। अनुमतिः सिनीवाली सरस्वती कुहू रजनी नन्दा राकेति। तद्वर्षपुरुषाः श्रुतधर वीर्यधर वसुन्धरेशन्धर संज्ञा भगवन्तं वेदमयं सोमम् आत्मानं वेदेन यजन्ते। स्वगोभिः पितृदेवेभ्यो विभजन् कृष्णशुक्लयोः प्रजानां सर्वासां राजान्धः सोमो न आस्त्विति। एवं सुरोदाद् बहिस्तद्विगुणः समानेनावृतो घृतोदेन यथा पूर्वः कुशद्वीपो यस्मिन् कुशस्तम्भो देवकृतस्तद्वीपाख्याकरो ज्वलन इवापरः स्वषष्परोचिषा दिशो विराजयति। तद्वीपपतिः प्रियव्रतो राजन् हिरण्यरेता नाम स्वं द्वीपं सप्तभ्यः स्वपुत्रेभ्यो यथाभागं विभज्य स्वयं तप आतिष्ठत। वसुदान दृढरुचि नाभिगुप्त स्तुत्यव्रत विविक्त वामदेव नामभ्यः। तेषां वर्षेषु सीमागिरयो नद्यश्चाभिज्ञाताः सप्तैव। चक्रश्चतुश्शृङ्गः कपिलश्चित्रकूटो देवानीक ऊर्ध्वरोमा द्रविण इति। रसकुल्या मधुकुल्या मित्रविन्दा श्रुतविन्दा देवगर्भा घृतच्युता मन्त्रमालेति। यासां पयोभिः कुशद्वीपौकसः कुशलकोविदाभियुक्तकुलकसंज्ञा भगवन्तं जातवेदस्वरूपिणं कर्मकौशलेन यजन्ते। परस्य ब्रह्मणः साक्षात् जातवेदोऽसि हव्यवाट् देवानां पुरुषाङ्गानां यज्ञेन पुरुषं यजेति। तथा घृतोदाद् बहिः क्रौञ्चद्वीपो द्विगुणः स्वमानेन क्षीरोदेन परित उपक्लृप्तो वृतो यथा कुशद्वीपो घृतोदेन यस्मिन् क्रौञ्चो नाम पर्वतराजो द्वीपनाम निर्वर्तक आस्ते। योऽसौ गुहप्रहरणोन्मथित नितम्बकुञ्जोऽपि क्षीरोदेनासिच्यमानो भगवता वरुणेनाभिगुप्तो विभयो बभूव। तस्मिन्नपि प्रियव्रतो घृतपृष्ठो नामाधिपतिः स्वे द्वीपे वर्षाणि सप्त विभज्य तेषु पुत्रनामसु सप्तरिक्थादान् वर्षपान् निवेश्य स्वयं भगवान् भगवतः परमकल्याणयशस आत्मभूतस्य हरेश्चरणारविन्दमुपजगाम। आमो मधुरुहो मेघपृष्ठः सुधामा भ्राजिष्ठो लोहितार्णो वनस्पतिरिति। घृतपृष्ठसुतास्तेषां वर्षगिरयः सप्तैव नद्यश्चाभिख्याताः। शुक्लो वर्धमानो भोजन उपबर्हिणो नन्दो नन्दनः सर्वतो भद्र इति। अभया अमृतौघा आर्यका तीर्थवती वृत्तिरूपवती पवित्रवती शुक्लेति।
यासाम् अम्भः पवित्रममलमुपयुञ्जानाः पुरुषऋषभद्रविणदेवकसंज्ञा वर्षपुरुषा आपोमयं देवम् अपां पूर्णेनाञ्जलिना यजन्ते। आपः पुरुषवीर्यास्थ पुनन्तीर्भूर्भुवः सुवः तानः पुनीतामिवघ्नीः स्पृशतामात्मना भुव इति। एवं पुरस्तात् क्षीरोदात् परित उपवेशितः शाकद्वीपो 32 लक्षयोजनायामः समानेन च दधिमण्डोदेन परितो यस्मिन् शाको नाम महीरुहः स्वक्षेत्रव्यपदेशको यस्य महासुरभिगन्धस्तं द्वीपमनुवासयति। तस्यापि प्रयव्रत एवाधिपतिर्नाम्ना मेधातिथिः सोऽपि विभज्य 7 वर्षाणि पुत्रनामानि तेषु स्वात्मजान् पुरोजव मनोजव पवमान धूम्रानीक चित्ररेफ बहुरूप विश्वधार संज्ञान् निधाप्याधिपतीन् स्वयं भगवत्यनंत आवेशितमतिस्तपोवनं प्रविवेश। एतेषां वर्षमर्यादा गिरयो नद्यश्च सप्त सप्तैव ईशान उरुशृङ्गो बलभद्रः शतकेसरः सहस्रस्रोतो देवपालो महानस इति अनघायुर्दा उभयस्पृष्टिरपराजिता पंचपदी सहस्रश्रुतिर्निजधृतिरिति। तद्वर्षपुरुषा ऋतव्रत सत्यव्रत दानव्रतानुव्रत नामानो भगवन्तं वाय्वात्मकं प्राणायाम विधूत रजस्तमसः परमसमाधिना यजन्ते। अन्तः प्रविश्य भूतानि यो बिभर्त्यात्मकेतुभिः अन्तर्यामीश्वरः साक्षात् पातु नो यद्वशे स्फुटम्। एवमेव दधिमण्डोदात् परतः पुष्करद्वीपस्ततो द्विगुणायामः समन्तत उपकल्पितः समानेन स्वादूदकेन समुद्रेण बहिरावृतो यस्मिन् बृहत् पुष्करं ज्वलनशिखामलकनकपत्रायुतायुतं भगवतः कमलासनस्याध्यासनं परिकल्पितम्। तद्वीपमध्ये मानसोत्तरनामैक एवार्वाचीन पराचीन वर्षयोर्मर्यादा चलो अयुतयोजनोच्छ्रायायामो यत्र तु चतसृषु दिक्षु 4 पुराणि लोकपालानाम् इन्द्रादीनां यदुपरिष्टात् सूर्यरथस्य मेरुं परिभ्रमतः संवत्सरात्मकं चक्रं देवानाम् अहोरात्राभ्यां परिभ्रमति। तद्वीपस्याप्यधिपतिः प्रयव्रतो वीतिहोत्रो नामैतस्यात्मजौ रमणकधातकी नामानौ वर्षपति नियुज्य स स्वयं पूर्वजवद् भगवत्कर्मशील एवास्ते। तद्वर्षपुरुषा भगवन्तं ब्रह्मरूपिणं सकर्मकेण कर्मणाराधयन्ति इदं च उदाहरन्ति। यत्तत्कर्ममयं लिङ्गं ब्रह्मलिङ्गं जनोर्चयेत् एकान्तमद्वयं शान्तं तस्मै भगवते नम इति। ऋषिरुवाच ततः परस्ताल्लोकालोकनामाचलो लोकालोकयोरन्तराले परित उपक्षिप्तः। यावन्मानसोत्तरमेर्वोरन्तरं तावती भूमिः काञ्चन्यन्या दर्शतलोपमा यस्यां प्रहितः पदार्थो न कथञ्चित् पुनः प्रत्युपलभ्यते तस्मात् सर्वसत्त्वपरिहृतासीत्। लोकालोक इति समाख्या यदनेनाचलेन लोकालोकस्यान्तर्वर्तिना अवस्थाप्यते। स लोकत्रयान्ते परित ईश्वरेण विहितो यस्मात् सूर्यादीनां ध्रुवापवर्गाणां ज्योतिर्गणानां गभस्तयोर्वाचीनां स्त्रीन्लोकानावितन्वाना न कदाचित् पराचीना भवितुमुत्सहन्ते तावदुन्नहनायामः। एतावान् लोकविन्यासो मानलक्षणसंस्थाभिर्विचिन्तितः कविभिः स तु 50 कोटिगणितस्य भूगोलस्य तुरीयभागोऽयं लोकालोकाचलः। तदुपरिष्टात् चतसृश्वासा स्वात्मयोनिनाखिल जगद्गुरुणाधिनिवेशिता ये द्विरदपतय ऋषभः पुष्करचूडो वामनो अपराजित इति सकललोकस्थितिहेतवः तेषां स्वविभूतीनां लोकपालानां च विविधवीर्योपबृंहणाय भगवान् परममहापुरुषो महाविभूतिपतिरन्तर्याम्यात्मनो विशुद्धसत्त्वं धर्मज्ञानवैराग्यैश्वर्याद्यष्टमहासिद्ध्युपलक्षणं विश्वक्सेनादिभिः स्वपार्षदप्रवरैः परिवारितो निजवरायुधोपशोभितैर्निजभुजदण्डैः सन्धारयमाणस्तस्मिन् गिरिवरे समन्तात् सकललोकस्वस्तय आस्ते। आकल्पमेवं वेषं गत एष भगवान् आत्मयोगमायया विरचित विविधलोकयात्रा गोपीथायेत्यर्थः। योऽन्तर्विस्तार एतेन ह्यलोकपरिमाणं च व्याख्यातं यद् बहिर्लोकालोकाचलात्। ततः परस्ताद् योगेश्वरगतिं विशुद्धामुदाहरन्ति। अंडमध्यगतः सूर्यो द्यावा भूम्योर्यदन्तरं सूर्याण्डगोलयोर्मध्ये कोट्यः स्युः 25। मृतेण्ड एष एतस्मिन् यदभूत् ततो मार्तण्ड इति व्यपदेशः। हिरण्यगर्भ इति यद् हिरण्याण्डसमुद्भवः। सूर्येण हि विभज्यन्ते दिशः खं-द्यौर्महीभिदा स्वर्गापवर्गौ नरकारसौ कांसि च सर्वशः देवतिर्यं मनुष्याणां सरीसृपसवीरुधां
सर्वजीवनिकायानां सूर्य आत्मा दृगीश्वरः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे भुवनकोशवर्णने समुद्रवर्षसन्निवेशपरिमाणलक्षणो 20ोऽध्यायः।